श्रीशनिरक्षाकवचम् शनैश्चरं नमस्यामि नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रहसतम नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि पालयस्व मम प्रभो क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वं महाभागं रक्ष मां भयतः सदा अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि श्रीशनैश्चरम् यस्य दृष्टा महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं न भयं तस्य चायेत त्वत्प्रसादान्महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनित्यशः दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन सर्वबाधाप्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वं नमामि श्रीशनैश्चरम् यः पठेत् श्रद्धया नित्यं कवचं शनिसंहितं तस्य पीडा न भवति प्रसन्नो भव शनिप्रभो श्रीशनिरक्षाकवचं सम्पूर्णम्।